ॐ देवराजसेव्यमानपावनाघ्रिपङ्कजं व्यालयज्ञसुत्रमिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्दितं दिगम्बरं काशिकापुरादिनाथकालभैरवं भजे भानुकोटिभास्वरं भवावदितारकं परं नीलकण्ठमिस्फितार्तदायकं त्रिलोचनम् कालकालमम्बुजाशमक्षशूलमक्षरम् काशिकापुरादिनाथ कालभैरवं भजे शूलटङ्कपाशदण्डपानिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं भीमविक्रम प्रभुविचित्रताण्डवं प्रियं काशिकापुरादिनाथकालभैरवं भजे भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवसलसितसमस्तलोकविग्रहम् विनिग्नमनोज्ञेन हेम किङ्कनीलसत्कटि काशिका काशिकापुरादिनात् कालभैरवं भजे धर्मसेतुपालकम् अधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णशेषपाशोभिताङ्गमण्डलं काशिकापुरादिनात् कालभैरवं भजे रत्नपादुकाप्रभाभिरामपादगयुग्मक नित्यमदितयमिष्टदैवतं निरञ्जनं मृत्युदर्पनाशनं करालद्रष्टमोक्षनं काशिकापुराधिनाथकालभैरवं भजे अट्टासभिन्नपद्मजाण्डकोशसन्तति दृष्टिपातनष्टपापजालमुग्नशासनं अष्टसिद्धिदायकं कपालमालिकन्धरं काशिकापुराधिनाथ भजे भूतसङ्गनायकं विशालकीर्तिदायकं काशीवासलोकपुण्यपापशोधकं का विभुं नीतिमार्गकोविदं पुरातनं जगत्पति काशिका पुरा कालभैरवं भजे कालभैरवष्टकपटन्ति का ए मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनं शोकमोहदैनलोभकोपतापनाशनं ते प्रयान्ति कालभैरवाघ्रिसन्धिध्रुवम् इति श्रीमन्तशङ्कराचार्यविरचितकालभैरवष्टकं सम्पूर्णम्